ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ वेनस्तत्पश्चात्परमङ्गुहायदत्र विश्वं भवत्येकरूपम् इदं पृश्नीरदुहज्जायमाना स्वर्विदो अभ्यानूषतव्राः प्रतद्वो चेदमृतस्य विद्वान् गन्धर्वो धामा परमङ्गुहायत त्रीणि पदानि निहिता गुहा आस्ययस्तानि वेद स पितुष्पिता सत स नः पिता जनीता स उत बन्धुर्धामानि वेद भुवनानि विश्वा यो देवानान्नामध एक एव तं सम्प्रश्नं भुवनायन्ति सर्वा परिद्या वा पृथिवी सद्य आयमुपातिष्ठे प्रथमजामृतस्य वाचमिव वक्तरि भुवनेष्ठा दास्युरेष नन्वे एषो अग्निः परिविश्वा भुवनान्यायमृतस्य तन्तुं विततं दृशेकम् यत्र देवा अमृतमानशानाः समाने यो नावध्यैरयन्त दिव्यो गन्धर्वो भुवनस्य यस्पतिरेक एव नमस्यो विक्ष्वीड्याः तन्त्वा आयौमि ब्रह्मणा दिव्यदेव नमस्ते अस्तु दिविते सधस्थम् दिवि स्पृष्टो यजतः सूर्यत्वगवयाता हरसो दैव्यस्य मृडाद्गन्धर्वो भुवनस्य यस्पतिरेक एव नमस्यः सुषेवाः अनवद्याभिः समूजग्म आभिरप्सरास्वपि गन्धर्व आसीत् समुद्र आसां सदनम् आहुर्यतः सद्य आच परा आचयन्ते अभ्रिये दिद्युन्नक्षत्रिये या विश्वावसुं गन्धर्वं सचध्वे ताभ्यो वो देवेर्नम इत्कृणोमि याः क्लन्दास्तमीषे च योक्षका मामनोमुहाः ताभ्यो गन्धर्वपत्नीभ्योऽप्सराभ्यो करन्नमाः आदो यदवधावत्यवत्कमधिपर्वतात् तत्ते कृणोमि भेषजं शुभे एष जंयताससे आदङ्गा कुविदङ्गा शतं याभे एष जानीते तेषामसि त्वमुत्तममनास्रावमरोगणम् नीचैः कनन्त्यसूरा अरुस्राणामिदं महत् तदा आस्रावस्य भेषजं तदुरोगमनीनशत उपाजेका उद्भरन्ति समुद्रादधि भेषजं तदा आस्रावस्य भेषजं तदुरोगमशेषमत अरुस्राणामिदं महत्पृथिव्या अध्युद्भृतं तदा आस्रावस्य भेषजं तदुरोगमनीनशत शन्नो भवन्त्वप ओषधयः शिवाः इन्द्रस्य वज्रो अपहन्तु रक्षस आराद्विसृष्टा इषवः पतन्तु रक्षसाम् दीर्घायुत्वाय बृहतेरणायारिष्यन्तो दक्षमाणाः सदैव मणिं विष्कन्धदूषाणं जङ्गिडं बिभ्रुमो वयम् जङ्गिडो जम्भाद्विषाराद्विष्कन्धादभिशोचनात् मणिः सहस्रवीर्यः परेणः पातु विश्वताः अयं विष्कन्धं सहतेयं बाधते अत्रिणाः अयं नो विश्वभे एषजो जङ्गिडः पात्वं हसः देवैर्दत्तेन मणिना आजङ्गीडेन मयो भुवा विष्कन्धं सर्वारक्षांसि व्यायामे साहामहे शणश्च मा जङ्गिडश्च विष्कन्धादभिरक्षताम्। अरण्यादन्य आभृतः कृष्या अन्योरसेभ्यः। कृत्यादोषेरयं मणिरथो अरातिदोषेः। अथो सहस्वाञ्जङ्गिडः प्रण आयो ॐ शितारिषत्। इन्द्राजुषस्वप्रवहाया आहिशोरहरिभ्यां पिबा असुतस्य मतेरिह मधोश्चकानश्चारुर्मदा आया। इन्द्राजठरन्नव्यो न पृणस्व मधोर्दिवो न अस्य सुतस्य स्वा अर्णोपत्वा मदा सुवाचो अगुः। इन्द्रस्तु राशान्मित्रो वृत्तं यो जघान यतीर्न बिभेदाबलं भृगुर्नः स सहे शत्रोन्मदे सोमस्य। आत्वा आविशन्तु सुतास इन्द्रपृणस्व कुक्षे विड्ढिशक्रधिये ह्यानाः। शुधेह वङ्गिरो मेजुषस्वेन्द्रा स्वयुग्भिर्मत्स्वेह महेरणाय। इन्द्रस्य नुप्रावो ओचं वीर्या आणियानि चकारा प्रथमानि वज्रे। अहन्न हि मन्वपस्ततर्दप्रवक्षणा अभिनत्पर्वतानाम्। अहन्न हिं पर्वते शिश्रियाणं त्वष्टा अस्मै वज्रं स्वर्यं ततक्षा। वाश्रा एव धेनवस्यन्दमाना अञ्जः समुद्रमवाजग्मुरापाः। वृषायमाणो अवृणीत सोमं त्रिकद्रुकेष्वपिबत्सुतस्य। आत्सायकं मघवा आदत्तवज्रमहन्नेनं प्रथमजामहीनाम्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।